सर्वप्रथम क्रम के अनुसार अथ दिव्या कवचम ओम अस्य श्री चंडी कवचस्य ब्रह्मा ऋषि अनुष्टुप छंद चामुंडा देवता अंगन्यासोक्ता मात्रो बीजम दिग्बंध देवता तत्त्वम श्री जगदम्बा प्रीत्यर्थे सप्तसती पाठंगत्वेन जपे विनियोगः ओम नमश्चंडिकायै मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामहो ब्रह्मवाच अस्तिगुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तस्य नृष्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चंडघंटेति कूष्मांडेति चतुर्थकं पंचमं स्कंदमातेति खष्टं कात्यायनीति च सप्तमं कालरात्री महागौरीति चाश्रमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रु मध्ये गतो रणे विषमे दुर्गमे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चित् स्वमरण संकटे नापदं तस्य पश्यामि शोक दुख भयं नहि ये स्तु भक्त्या स्मिता नूनं तेषां वृद्धि प्रजायते ये त्वां स्मरन्ति देवेशी रक्षसे तान्न संशयः प्रेत संसाधु चामुंडा बाराही महिकासना इन्द्रीगज समारूढ़ा वैष्णवी गरुड़ासना माहेश्वरी वृखारूढ़ा कौमारी सिकवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेत रूप धरा देवी ईश्वरी वृखवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरण भूषिता इत्येताः मात्र सर्वा सर्वयोग समन्विताः नानाभरण सौभाढ़्या नाना रत्नोपशोभिताः दृश्यन्ते रथमारूढ़ा देव्य क्रोध समाकुलाः शंखं चक्रं गदा शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारंगमायुधोत्तमम् दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधि युधानित्यं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिने त्राह्य मां देव दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्री आग्नेयाम् अग्निदेवता दक्षिणोऽवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणी मे रक्षेदसत्ता वैश्रविता एवं दस दिशो रक्षेत् चामुण्डा सौवाहना जया मे चाग्रता पातु विजया पातु कृशता अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखा मुद्योतनी रक्षेत् मामूर्धिं व्यवस्थिता मालाधारी लाटे च भ्रू रक्षेत् यशस्विनी त्रिनेत्रा च भूर्मध्ये यमघंटा च नासिके शङ्खिनी चक्षुर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्मूणे तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका आगद्रे चामृतकला जीवायां च सरस्वती दन्तान् रक्षतु कौमारी कणदेशे तु चण्डिका गण्डिकां चितघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वै कण्ठे नलिकां नलकूबरी अस्कन्द्योखग्नि रक्षेद् बाहूमे वजधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीश्च नखाच्छूले ईश्वरी रक्षेत् कुच्छौ रक्षेत् कुलेश्वरी रस्तनौ रक्षेत् महादेवी मनाशोक विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुहेश्वरी तथा पूतना कामिकां मूढुं गुधे महिकवाहिनी
कट्यां भगवती रक्षेत् जाननी विद्वांसिनी जंघे महाबला रक्षेत् सर्वकाम प्रदायिनी गुल्फ्योर नारसिंह च पादपृष्ठे तु तेजसी पादांगुली सुश्री रक्षेत् पादाधस्थलवासिनी नखान दस्तान कराली च केशान केशिनी रूम कूपेश कौवेरी त्वचंबागी सुरिता रक्त मज्जा वसा मांसान अस्थिमेधांसी पार्वती अंद्राणि काल रात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूड़ामणि सदा ज्वालामुखी नखज्वालामभेद्या सर्वसंधिषु शुक्रं ब्रह्माणि मे रक्षेत् छायायां छत्रे सुरिता अहंकारो मनोबुद्धिं रक्षेन् मे धर्मधारिणी प्राणापानौ तथा व्यानम उदानम च समानकम वज्रहस्ता च मे रक्षेत् प्राणम कल्याण शोभना रसे रूपे च गंधे च शब्दे स्पर्शे च योगिनी सत्तम रजस्तमश्चैव रक्षेन्नारायणीस्ता आयु रक्षत वाराही धर्मम रक्षत वैश्वी यशा कीर्तिम च लक्ष्मी च धनम विद्याम च चक्रिणी गोत्रमिन्द्राणि मे रक्षेन् पशून् मे रक्तचंडिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षत भैरवी पंथानम सुपथा रक्षेन मार्गम क्षेम करिता राज्यद्वारे महालक्ष्मीर विजया सर्वतः स्थिता रक्षाहीन तु यस्यानम वर्जितम कवचेन तु तत्सर्वम रक्ष मे देवी जयंती पापनाशिनी पद्मेकम न गच्छे तु यदिच्छे चुभ नात्मनः कवचेनावृते नित्यम यत्र यत्र गच्छति तत्र तत्तार्थलाभश्च विजय सर्वकामिका यन्निं चिन्तयते काम तन्तं प्राप्नोति निशितं परमैश्वर्यं मतुलं प्राप्स्ते भूतलेपमान निर्भयो जायते मर्त संग्रामे स्वसंग्रामे स्वपराजिता त्रैलोके तु भवेत् पूज्य कवचेनावृतापमान इदं तु दिव्या कवचं देवानां दुर्लभ या पठेत् पयतु नित्यं ते सद्यं सद्यान्युता दैवी कला भवेत्तस्य त्रैलोके स्वपराजिता जीवेत् वर्षतम सागरम अपमृत्यु विवर्जिता नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः अस्थावरं जंगमं चैव कृत्रिमं चापि विद्युत्सम अभिचाराणि सर्वाणि मंत्रयंत्राणि भूतले भूचराखे चराश्चैव जलजाश्चोपदेशिका सहजा कुलजा माला डाकिनी साकिनी तथा अंतरिक्षरा घोरा डाकिन्यस्य मावला ग्रहभूत विशासस्य यक्षगंधर्वराजसा ब्रह्मराक्षसवेताला कूष्मांडा भैरवादया नश्यन्ति दर्शनात् तस्य कवचे संहते मानोन्नतिर्भवेद् राज्ञस्तेजो विद्धिकरं परम यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपे सप्तसतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठन्ति मेदिन्यां संतति पुत्रपौत्रिकी देहांते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं लभते परमं रूपं शिवेन सह मोदते ओम इति दिव्याः कवचं संपूर्णम् अर्घलास्तोत्रम् ओम अस्य श्री अर्घलास्तोत्र मंत्रस्य विष्णु ऋषि अनुष्टुप छंद श्री महालक्ष्मीर देवता श्री जगदम्बाप्रीते सप्तसती पाठांगत्वेन जपे विनियोगः ओम नमश्चंडिकायै मार्कंडेय उवाच ओम जयंती मंगलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्तुते जय त्वं देवी चामुंडे जय भूतार्तिहारिणी जय सर्वगति देवी कालरात्रि नमोस्तुते मधुकैटभ विद्रा विविधा त्रिवरदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुर निर्नाशी भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीज बधे देवी चंडमुंड विनाशिने रूपं देहि जयं देहि यशो देहि दिशो जहि शुंभस्येन शुंभस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि दिशो जहि वंदितांघ्रि युगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि
अचिंत्यरूपचरिते सर्वशत्रुविनाशिने रूपं देहि जयं देहि यशो देहि दिशो जहि नतेभ्यः सर्वदा भक्त्या चन्द्रिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि अस्तुभ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिने रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सत्यं ये त्वामर्चन्ति भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यम आरोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहदुष्टामना संविदेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि देवि कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि सुरासुर शिरो रत्न निगृहीष्ट चरणे अम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुते देवी शाश्वत भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि इन्द्राणी पतिसद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचंड दौर्दंड दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्तजनोदात मदत्तानंदोदयम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणी तारिणी दुर्ग संसार सागर से कुलोद्भवम् यदमस्तोत्रं पठित्वा तु महास्तोत्रं पठेन् नरः स तु सप्तसती संख्यां वरमाप्नोति संपदाम् ओम इति दिव्यार्घ्यस्तोत्रं संपूर्णम्। अथ कीलकम्। ओम अस्य श्री कीलक मंत्रस्य शिवऋषि अनुष्टुप छंदः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थम सप्तसती पाठंगत्वेन जपे विनियोगः। ओम नमः चंडिकायै। मार्कण्डेय उवाच। ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमार्धधारिणे सर्वे तद्विजानीया मंत्राणामभिकीलकं सोऽपि क्षेमवाप्नोति शतं जाप्य तत्परः सिद्ध्यन्तु उच्चाटनादीनि वस्तूनि सकलान्यपि एतेन अस्तुवतां ने देवी अस्तोत्मात्रेण सिद्ध्यति न मंत्रो नौखदं तत्र न किञ्चिदभिविद्यते विना जापेन सिद्धेत सर्वोच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकसंकामिमां हरः कृत्वा निमन्त्रयामास सर्वमेव मिदं शुभम् अस्तोत्रं वैचण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तेर्न पुण्यस्य तां यथावन् नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथै सा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायिनां नित्यं जपति संस्फुटं स सिद्धि स गणसोऽपि गन्धर्वो जायते नरः न चैवाप्यततस्तस्य भयं क्वापि ह जायते
नाप मृत्यु असंजाति मृतो मोक्ष वाप्नुयात् ज्ञात्वा प्रारंभ कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्ये संपन्नमिदं प्रारंभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजले तत्सर्वं तत्प्रसादेन तेन जाप्यम् इदं शुभम् शनैस्तु जप्यमाने अस्मिन् अस्तोत्रे सम्पत्तिरुच्यकैः भवत्येव समग्रापि ततः प्रारम्भ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परमोक्ष अस्तूयते सा न किञ्जनैः ॐ इति देव्याः कीलकस्तोत्रं सम्पूर्णम्।